भक्त्या परमा शंभो शुभं कुरु मा भव सदा साम शिवाय नमः। अच्छा छोड़ अच्छा छोड़ दे। ओम चंदनी में दंतः जय हो भैया। चंदनी में दंतः वा प्रिया घोषगा भगवान विप्रजामते यो जान विन्दते हरि। ओम अक्षता मोबाइल दिख मोबाइल माला चढ़ाए निकाले में से जब से धीरे के थोड़े मार तो बड़ा वाला गेना के ठेकारे भी ना लिया नहीं आओ वहीं ए मतलब ओम हरि ओम ओम ओखरि परमो दद्धं पशुपति परमस्वरि अद्वादि चित्तारितारितः। ओम माल्यादेन सुगन्धेन माल्यादेन प्रभो मे हस्तानि पुष्पाणि पूजार्थं तद्गीताम्। ओम सदा शिवाय नमः। एकरे बाद देख गिराई के फोड़े ने कोनो बीए मत बनवा तरी दाम देख गिरा फोरम ना मना खेले से पूछ दादा। अरे हम ना फोड़। ओम त्रिजलं त्रिवराकारं त्रिनेत्रजागं त्रिजलपापसंहारं त्रिपत्रं शिवार्पणं ओम सदा साम शिवाय पुत्रं समर्पयामि सुगन्धिते सुगन्धिते। ओम हरि ओम शिवाय नमः। सुगंध द्रव्यं समर्पयामि। ओके चढ़ा जा मंगला के हम ओम हरि ओम ओम कांडार कांडार पुराण बरकत परिवार ना ना। ओम श्री भांग देखे में डटनी में हो देवकार खड़ी करिया। ओम बीज्यं धनो कपर्दिनो विशल्यो वाणवाउत अनेकस्यायि खव आभुरस्य संगी सुरासां शिवानव विजया पत्राणि समर्पयामि धतूर मदार। हर फूल जवन हो तो भगवान के चढ़ावा। क्योंकि हमारा मोबाइल ले देख लो कब तोड़ देगी ला रे मयो भवाय च शंकराय च भास्कराय च नमः शिवाय च शिवकराय च। जाए कि हमरो बदल लेता हूं। रोरी लड़का कुछ दे चढ़ावा तू तो न देख। ओम हरे भोगे परमेश बाहो जायान हेतु परिवर्तमान हस्तं दो विद्या भूतान विधान स्वान गुण परिमाण विश्वतः। ओम साम शिवाय नमः। नाना पर्व द्रव्याणि समर्पयामि। तां निपोषां करेश्वरी नित्यदेश्वर भूतानां तामेव पद्येश्वर सदा साम शिवाय नमः। गन्धानुलेपनं समर्पयामि। संकी धूप चाय अगरबत्ती। हरिविक्रमं देवं विक्रान्तः। ओम सदा साम शिवाय नमः। धूपं दर्शयामि। दिखाए कोई सामने रख दे। हे ना गिरा जला जाओ जला जला के शंकर जी के दिखा रहे बढ़िया। ओम दीपं च परमं शंभो धृतवती सुयोजिता दत्तगृहाण देवेश मम ज्ञानप्रदो भव। हम साम शिवाय नमः। दीपं दर्शयामि। धरवाणी तुम्हें हाथ धो ला अपन फेंक दियो तुमने भी अच्छे दुनिया में जानकारी के इसे पान दे और नहीं बाहर बाहर में खराब हो जाए झिल्ली बांध के ले जाते हैं को खाएंगे।